हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 25तमं दिनम्। एकवारं गतकक्षायाः पुनर्स्मरणं दृष्ट्वा वयम् अद्यतनपाठं पठामः। तत्र आद्गुणः, अदेङ्गुणः, तपरस्तत्कालस्य एकः पूर्वपरयोः तथा उरन्रपरः एतेषां पञ्चानाम् अपि वयम् अध्ययनं गतकक्षायाम् अथवा गतकक्षासु वयं कृतवन्तः। एकवारं स्थूलतया एकवारं पुनर्स्मरणं करिष्यामः। अद्य आद्गुणः इत्येतत्तु गुणविधायकं सूत्रं वर्तते। अत्र आत् इति पूर्वनिमित्तम्, अच् इति परनिमित्तं, यत्र अनयोः संयोगः भवति अत्र एकः पूर्वपरयोः इत्यनेन तत्र उभयोः अपि स्थानत्वं भवति। अतः तस्मिन् स्थाने गुणादेशः भवति। तत्र गुणवर्णाः के सन्ति? अदेङ्गुणः इत्यनेन आकारः, एकारः, ओकारः गुणसंज्ञकाः वर्णाः भवन्ति। एतेषु यः कोऽपि एकः वर्णः तत्र आदेशः भवितुम् अर्हति इति अस्य सूत्रस्य अर्थः। तथा उप प्लस् इन्द्रः इत्यत्र अकार इकारयोः संहितायां तत्र एकारः तत्र सिद्ध्यति। अतः उपेन्द्रः इति रूपं भवति। तद्वदेव गङ्गा उदकं तत्रापि ओकारादेशे कृते गङ्गोदकम् इति रूपसिद्धिः। तद्वदेव अन्यानि उदाहरणानि वयं दृष्टवन्तः। तथा अत्र तद्वदेव तत्र यदि परनिमित्त अच्वर्णः अवर्णः भवति तत्र अस्य सूत्रस्य प्रसक्तिः नास्ति इति वयं दृष्टवन्तः। यतः तत्र सवर्णदीर्घसन्धिः भवति, तत्र गुणसन्धिः न भवति इति कारणेन तत्र अस्य सूत्रस्य प्रसक्तिः नास्ति। परन्तु इदानीं सवर्णदीर्घसन्धेः अध्ययनम् अस्माभिः न कृतम् इति कारणेन तत्रापि अस्य सूत्रस्य प्रसक्तिः इदानीं सम्प्रति अस्ति। परन्तु अग्रे यदि वयं सवर्णदीर्घसन्धिं पठिष्यामः तदानीं सवर्णदीर्घसन्धिः तत्र अपवादत्वेन तत्र सवर्णदीर्घादेशं करिष्यति। इदानीं तत्र पुनः एकार ऐकार ओकार औकारयोः तत्रापि पुनः औकाराणां तत्रापि पुनः वृद्धिसन्धिः भवति इति वयं जानीमः। परन्तु इदानीं वृद्धिसन्धेः अध्ययनं न कृतम् इति कारणेन तत्रापि अस्य सन्धेः अथवा अस्य सूत्रस्य प्रसक्तिः सम्प्रति वर्तते एव। पुनः तत्र ऋकारलकारयोः स्थाने अपि अस्य सूत्रस्य प्रसक्तिः भवति। तत् कथम् इति वयं दृष्टवन्तः। उदाहरणम् अत्र आकारः, एकारः, ओकारः एतेषु यः कोऽपि एकः वर्णः तत्र आदेशः भवितुम् अर्हति इति वयं दृष्टवन्तः। तर्हि कः वर्णः तत्र भवति? अत्र कस्यापि तत्र स्थानतुल्यत्वं नास्ति। तर्हि कः वर्णः तत्र उचितः आदेशः भवति इति चेत् तत्र सहायकृतसूत्रमेकं तत्र भवति उरन्रपरः इति। तत्र उरन्रपरः इत्यनेन तत्र यत्र यत्र यः कोऽपि अन्वर्णः ऋकारस्य स्थाने भवति सः अन्वर्णः न केवलम् अन्वर्णः भवति, सः अन्वर्णः सर्वदा रपरः एव भवति इति अस्य सूत्रस्य अर्थः। यत्र यत्र अन्वर्णः नाम अत्र अकार उरन्रपरः इत्यत्र नकारः पूर्वनकारः, अतः अकारः इकारः उकारः। यत्र यत्र ऋकारस्य स्थाने अकारः वा इकारः वा उकारः वा भवति सर्वदा ते वर्णाः पृथक् न भवन्ति, सर्वदा रपराः एव भवन्ति। अतः आ प्लस् रेफ तथा अर् अल् इर् इल् उर् उल् एवमेव भवति। अत्र पश्यामः चेत् अस्मिन् स्थाने अकारः, एकारः, ओकारः यः कोऽपि वर्णः तत्र भवति इति उच्यते। तत्र अकारः ऋकारस्य स्थाने विधीयते इति कारणेन अत्र ऋकारः पृथक् न भवति, सर्वदा रपरः एव भवति। अतः अर् इति तत्र भवति इति अस्य सूत्रस्य अर्थः। पुनः तत्र रकारः इत्यनेन केवलं रेफः एव गृह्यते वा इति चेत् तथा नास्ति। अत्र र इति प्रत्याहारः। अत्र ळन् इति माहेश्वरसूत्रे लकारोत्तर अकारः अनुनासिकसंज्ञकः वर्तते। अतः तेन रकारादारभ्य लकारोत्तर अकारपर्यन्तं तत्र प्रत्याहारनिर्माणं भवति। अतः र प्लस् आ इत्यनेन र प्रत्याहारः भवति। तत्र रेफः लकारः उभयोः अपि ग्रहणं तत्र भवति।
उदाहरणं दृष्टवन्तः कृष्ण प्लस् ऋद्धि इत्यत्र अकार ऋकारयोः संहितायाम् अर् इति आदेशे कृते कृष्णर्धि इति रूपसिद्धिः। तद्वत् एव प्रथम ऋकारः अत्रापि अकार ऋकारयोः संहितायाम् अदादेशे कृते प्रथमर्कारः एवमेव भवति। अत्र ह्रस्वः वा ऋकारः भवतु दीर्घः वा ऋकारः भवतु उभयत्रापि अर् इत्येवमेव तत्र भवति। अत्र एकत्र अर् अन्यत्र आर् इत्येवं तथा नास्ति, सर्वत्रापि अर् इत्येव भवति। इति ऋकारः वर्णः एक कोऽपि परवर्णः भवति तत्र अर् इत्येव आदेशः। तद्वत् एव लकारवर्णः भवति चेत् अल् इत्येवम् आदेशः भवति इति दृष्टवन्तः। पुनः तत्र लकारस्य उदाहरणानि वयं दृष्टवन्तः। तवल्कारः महल्कारः एवम् उदाहरणानि वयं दृष्टवन्तः। अन्यानि उदाहरणानि अपि वयं दृष्टवन्तः। एवं गतकक्षां वयं समापितवन्तः। इदानीम् एकवारं मूलपाठं पठित्वा वयम् अग्रे चरामः। अत्र एतावत्पर्यन्तं वयं कृतवन्तः गतकक्षासु इति चिन्तयामि। वान्तो हि प्रत्यये एतत् समाप्तम्। इदानीम् एकः पूर्वपरयोः एतत् सूत्रम् अस्माकं लघुसिद्धान्तकौमुद्यां नास्ति, अतः सिद्धान्तकौमुद्याः एतत् सूत्रं स्वीकृतं वर्तते। तत्र विवरणम् इत्यधिकृत्य इत्येवम् अस्ति। अतः इतः परं यानि सूत्राणि उच्यन्ते तानि सर्वाणि अपि तत्र सर्वत्रापि एकः पूर्वपरयोः इत्यस्य अधिकारः तत्र भवति इति आशयः। तद्वत् एव अग्रिमं सूत्रम् आद्गुणः इति एकं विधिसूत्रं, गुणविधायकं सूत्रम्। अत्र अवर्णाद् अचि परे पूर्वपरयोर् एकः गुणः आदेशः स्यात्। अवर्णात् परे यदि अच् वर्णः भवति तदानीम् उभयोः स्थाने पूर्वपरयोः उभयोः स्थाने एकः गुणवर्णः तत्र आदेशः भवति एवम् अत्र उक्तमस्ति। तत्र उपेन्द्रः इति उदाहरणं, तद्वत् एव गङ्गोदकम् इत्यपि उदाहरणम्। अग्रे अदेङ् गुणः इत्यत्रापि अत् एङ् च गुणसंज्ञः स्यात्। अत् एङ् च गुणसंज्ञः स्यात्। अत्र पूर्णविवरणं न दत्तम्। अत्र अत् इत्यत्र तपरकरणं वर्तते, अतः ह्रस्वः एव अकारः भवति। एङ् इत्यत्रापि तपरकरणं कृतं वर्तते, ततः दीर्घः एकारः दीर्घः औकारः च तत्र गृह्यते। प्लुतोकारः वा प्लुत एकारः वा तत्र न गृह्यते। अतः अत एङ् च गुणसंज्ञः स्यात् इत्यनेन अकारः एकारः ओकारः त्रयाणां वर्णानां गुणसंज्ञा भवति। पुनः तपरस्तत्कालस्य इत्यत्रापि तः परः यस्मात् सः तथा तात् परः च। अत्र तपरः इत्यत्र उभयता तत्र विग्रहवाक्यं भवति। बहुव्रीहि समासे तथा तत्पुरुषसमासे च तदानीं तः परः यस्मात् सः इति बहुव्रीहौ विग्रहवाक्यं। तद्वत् एव तात् परः अत्र तत्पुरुषविग्रहवाक्यं भवति। अत्र उच्चार्यमान समकालस्य एव संज्ञा स्यात्। अत्र उच्चार्यमान समकालस्य एव संज्ञा स्यात्। यत्र यस्मात् परं तपरः अस्ति, तकारः अस्ति, सः वर्णः तत्कालसदृशानां सवर्णानामेव ग्रहणं करोति इति अत्र आशयः। एतत् स्पष्टमिति अहं चिन्तयामि। अग्रे उपदेशे अजनुनासिक इत्। अत्र एतत् सूत्रं वयमिदानीं न दृष्टवन्तः, यतः एतत् सूत्रं पूर्वस्मिन् प्रकरणे एव वयं दृष्टवन्तः इति कारणेन अत्र न दृष्टम्। इदानीं पुनः एकवारम् अत्र व्याख्यां पश्यामः। अत्र उपदेशे अनुनासिकः अच् इत् संज्ञः स्यात्। अत्र उपदेशे इत्युक्ते आद्योच्चारणम् इति उच्यते उपदेशो नाम। अत्र आद्य उच्चारणे इत्युक्ते पाणिनिना अथवा कात्यायनेन वा पतञ्जलिना वा यत्किमपि प्रथमवारम् उच्यते तद् सः उपदेशः भवति। तत्र यः कोऽपि अनुनासिकवर्णः भवति चेत् तस्य अनुनासिकस्वरस्य
इत्संज्ञा भवति इति अर्थः। तर्हि अत्र प्रतिज्ञानुनासिक्याः पाणिनीयाः। तर्हि वयं कथं जानीमः? अत्र लन् सूत्रे लकारोत्तराकारः अनुनासिकः इति वयं कथं जानीमः इति चेत् प्रतिज्ञानुनासिक्याः पाणिनीयाः पाणिनीयमतं आचरन्तः ये सन्ति ते जानन्ति यत्र यत्र अनुनासिकवर्णः अस्ति, यत्र अनुनासिकवर्णः नास्ति इति ते स्वयं जानन्ति। अतः अत्र तादृश अनुनासिकवर्णाः अत्र इत्संज्ञां प्राप्नुवन्ति इति अत्र उच्यते। तद्वत् एव लन् सूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेफः रलयोः संज्ञा। अत्र लन् सूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेपः इत्युक्ते रेपः तेन सह कः वर्णः उच्चार्यते? लन् सूत्रे विद्यमानः अवर्णः। अतः रेफः प्लस् अवर्णः रा इति भवति। अतः रा इति प्रत्याहार निर्माणम् अत्र एतादृशम् अत्र उच्यते व्याख्याने। लन् सूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेफः रलयोः संज्ञा भवति। अतः रा इति प्रत्याहार निर्माणम् अत्र भवति। सः प्रत्याहारः रलयोः संज्ञा भवति। अतः रलयोः संज्ञा र इति उच्यते। अत्र एवम् अवगम्यते। तद्वदेव अग्रिमं सूत्रम् उरन् रपरः इत्यत्रापि ऋ इति 30 संज्ञा इत्युक्तम्। अत्र ऋ इत्यनेन कति सवर्णाः गृह्यन्ते? 30 वर्णाः तत्र गृह्यन्ते इति वयं जानीमः। अतः 30 वर्णानां संज्ञा ऋ इति पूर्वम् उक्तम्। तत्स्थाने यः अन् भवति सः रपरः सन् एव प्रवर्तते। तत्र यत्र ऋकारस्य स्थाने 30 सवर्णाः सन्ति, अतः ऋकार लकारः अपि तत्र गृह्यते। अतः ऋकार लकारयोः स्थाने यः कोऽपि अन्वर्णः उच्यते सर्वदा सः अन्वर्णः रपरः एव भवति इति तत्र अर्थः। अत्र उदाहरणं दृष्टं कृष्णर्धिः इति उदाहरणं, तवल्कारः इत्यपि उदाहरणं तत्र। अत्र प्रश्नाः सन्ति वा मूलपाठे? महोदय नमस्कारः। नमस्कारः। तवल्कारः एकवारं पुनरेकवारं विशदीकरोतु। कृष्णार्थे अवगतं। तवल्कारः अत्र किञ्चित् विभजनं कृत्वा वदतु कृपया। तावदेव तव लकारः इति पदद्वयं रि आगच्छति वा? लकारः ऋ न लकारः भवति। तव प्लस् लकारः अकार लकारयोः अल् इति आदेशः भवति। अतः तौ अल् कारः तवल्कारः। लकार ऋ अनन्तरं लृ आगच्छति तदेव किल? आम् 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 तद् लृ इति न उच्यते, अत्र लृ इति उच्यते। नमस्ते महोदय। नमस्ते। इति पुनः विवरणं कर्तुं शक्यते वा? कस्य विवरणं? तत्कालस्य न किं तत्कालस्य इति अर्थं किम्? तत्कालस्य तत् इदानीम् अनुदिसवर्णस्य च प्रत्ययः इत्यनेन सवर्णाः गृह्यन्ते। तत्र यदि तपरः अन्वर्णः भवति चेत् तदानीं तत्कालस्य एव सवर्णस्य ग्रहणं करोति इति अर्थः। So if there are 18 characters, so tatkalasya means any letter which has equivalent duration of this tapara krita letter. नमस्ते महोदय। नमस्ते। आत् सर्वदा पञ्चमी निर्दिश्यते वा? अत्र आद्गुणः इत्यत्र आत् इति पञ्चमी। न बट् किन्तु आकारस्य कपनकरणस्य आवश्यकमेव नास्ति। आम् आम् केवलम् आकारस्य एव आवश्यकं भवति इति कारणेन वयं वक्तुं शक्नुमः वा? आम् तप्रकरणं सर्वदा माहेश्वरसूत्रे विद्यमानानां वर्णानामेव भवति। अत्र आकारः माहेश्वरवर्णेषु नास्ति, अतः तत्र न कृतम्।
Okay, so in general, at gunaha, at is the panchami. Okay, and if it is the tapara, okay, by default we take it from Vyakhana that it is the panchami rupam of akara. So it captures rasvakara and dirghakara. That's how the actual Vakya goes. Now if you bring in why it is now, why not it is a taparakrita akara. If you take that way, at gunaha, if you take that way, if it is a taparakrita akara, then what would be the vibhakti of that one? That Panchami, no, At will be just, it will be just Prathama. It will be Prathama, yes. Akara. It will be Prathama. So if it is a Prathama, then the sutra will not say anything about Puranimittam. The only Panchami will be the word which says about Puranimittam, right? Tasmadeti Uttarasya. If it is a Prathama, then you cannot have Puranimittam in this sutra. Then At actually it may become a Viseshanam to Guna or something else. Maybe you can say the Guna letter will come as Adesha, which is some, which is Akara. That's how it gives some wrong meaning. So that's why we completely ignore Taparakaranam here. But we'll come to that, your second part, where you said Akara cannot have Taparakaranam, only Rasvakara can have Taparakaranam. That we'll clarify in the Vriddhi Sutrams. Panchasutrani vayam samapitavantah Gunasandhi prakarane. Astu, dhanyavadaha. Vayam agrimakakshayam melishyamaha.